अथ षडधिकशततमः सर्गः। एवमुक्त्वा तु विरते रामे वचनमर्थवत् ततो मन्दाकिनीतीरे रामम् प्रकृतिवत्सलम् उवाच भरतश्चित्रम् धार्मिको धार्मिकम् वचः को हि स्यादीदृशो लोके यादृशस्त्वमरिन्दमा न त्वाम् प्रव्यथयेद्दुःखम् प्रीतिर्वा न प्रहर्षयेत् सम्मतश्चापि वृद्धानाम् तांश्च पृच्छसि संशयान् यथा मृतस्तथा जीवन् यथा सति तथा सति यस्यैष बुद्धिलाभः स्यात् परितप्येत केन सह परावरज्ञो यश्च स्याद्यथा त्वम् मनुजाधिपा स एव व्यसनम् प्राप्य न विषीदितुमर्हति अमरोपमसत्त्वस्त्वम् महात्मा सत्यसङ्गरः सर्वज्ञः सर्वदर्शी च बुद्धिमांश्चासि राघव न त्वामेवम् गुणैर्युक्तम् प्रभवा भव कोविदम् अविषह्यतमम् दुःखमासादयितुमर्हति प्रोषिते मयि यत्पापम् मात्रा मत्कारणात् कृतम् क्षुद्रया तदनिष्टम् मे प्रसीदतु भवान् मम धर्मबन्धेन बद्धोऽस्मि तेने माम् नेहमातरम् हन्मि तीव्रेण दण्डेन दण्डार्हाम् पापकारिणीम् कथम् दशरथाज्जातः शुभाभिजनकर्मणः जानन् धर्ममधर्मम् च कुर्याम् कर्म जुगुप्सितम् गुरुः क्रियावान् वृद्धश्च राजा प्रेतः पितेति च तातम् न परिगर्हेऽहम् दैवतम् चेति संसदि को हि धर्मार्थयोर्हीनमीदृशम् कर्म किल्बिषम् स्त्रियः प्रियचिकीर्षुः सन् कुर्याद्धर्मज्ञधर्मवित् अन्तकाले हि भूतानि मुह्यन्तीति पुरा श्रुतिः राज्ञैवम् कुर्वता लोके प्रत्यक्षा सा श्रुतिः कृता साध्वर्थमपि सन्धाय क्रोधान् मोहाच्च साहसात् तातस्य यदतिक्रान्तम् प्रत्याहरतु तद्भवान् पितुर्हि समतिक्रान्तम् पुत्रो यः साधु मन्यते तदपत्यम् मतम् लोके विपरीतमतोऽन्यथा तदपत्यम् भवानस्तु मा भवान् दुष्कृतम् पितुः अतियत्तत्कृतम् कर्म लोके धीरविगर्हितम् कैकेयीम् माम् च तातम् च सुहृदो बान्धवांश्च नः पौरजानपदान् सर्वान् स्त्रातुम् सर्वमिदम् भवान् क्व चारण्यम् क्व च क्षात्रम् क्व जटाः क्व च पालनम् ईदृशम् व्याहतम् कर्म न भवान् कर्तुमर्हति एष हि प्रथमो धर्मः क्षत्रियस्याभिषेचनम् येन शक्यम् महाप्राज्ञप्रजानाम् परिपालनम् कश्च प्रत्यक्षमुत्सृज्य संशयस्थमलक्षणम् आयतिस्थम् चरेद्धर्मम् क्षत्रबन्धुरनिश्चितम् अथ क्लेशदमेव त्वम् धर्मम् चरितुमिच्छसि धर्मेण चतुरो वर्णान् पालयन् क्लेशमाप्नुहि चतुर्नामाश्रमाणाम् हि गार्हस्थ्यम् श्रेष्ठमुत्तमम् आहुर्धर्मज्ञधर्मज्ञास्तम् कथम् त्यक्तुमिच्छसि श्रुतेन बालस्थानेन जन्मना भवतो ह्यहम् स कथम् पालयिष्यामि भूमिम् भवति तिष्ठति हीनबुद्धिगुणो बालो हीनस्थानेन चाप्यहम् भवता च विना भूतो न वर्तयितुमुत्सहे इदम् निखिलमप्यग्र्यम् राज्यम् पित्र्यमकण्टकम् अनुशाधिस्व धर्मेण धर्मज्ञ सह बान्धवैः इहैव त्वाभिषिञ्चन्तु सर्वाः प्रकृतयः सह ऋत्विजः स वसिष्ठाश्च मन्त्रविन्मन्त्रकोविदाः अभिषिक्तस्त्वमस्माभिरयोध्याम् पालने व्रज विजित्य तरसा लोकान् मरुद्भिरिव वासवः ऋणानि त्रीण्यपाकुर्वन् दुर्हृदः साधु निर्दहन् सुहृदस्तर्पयन् कामैस्त्वमेवात्रानुशाधि माम् अद्यार्यमुदिताः सन्तु सुहृदस्तेऽभिषेचने अद्य भीताः पलायन्तु दुष्प्रदास्ते दिशो दश आक्रोशम् मम मातुश्च प्रमृज्य पुरुषर्षभा अद्य तत्र भवन्तम् च पितरम् रक्ष किल्बिषात् शिरसा त्वाभियाचेऽहम् कुरुष्व करुणाम् मयि बान्धवेषु च सर्वेषु भूतेष्विव महेश्वरः
अथवा पृष्ठतः कृत्वा वनमेव भवानितः गमिष्यामि भवता सार्धमप्यहम् तथा विरामो भरतेन ताम् यथा प्रसाद्यमानः शिरसा महीपतिः न चैव चक्रे गमनाय सत्त्ववान् मतिम् पितुस्तद्वचने प्रतिष्ठितः तदद्भुतम् स्थैर्यमवेक्ष्य राघवे समञ्जनो हर्षमवाप दुःखितः न यात्ययोध्यामिति दुःखितो भवत्स्थिरप्रतिज्ञत्वमवेक्ष्य हर्षितः तमृत्विजो नैगमयूथवल्लभास्तथा विसञ्ज्ञाश्रुकलाश्च मातरः तथा ब्रुवाणम् भरतम् प्रतुष्टुवः प्रणम्य रामम् च ययाचिरे सः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 6अधिकशततमः सर्गः।